सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जैन्यं महाकालम् ओंकारमलेश्वरं वरेल्यं वैद्यनाथं च डाकिन्यां भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं दुष्मेशं तु शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रान्तपठेन्नरः सप्तजन्म कृतं पापं क्षम्रणेन विनश्यति। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षीयमामृतात्। ॐ नमः शिवाय। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखेरबिल्वपत्रे च अचिद्रे कोमले शुभे शिवपूजा करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे चुद्यन्ति सर्वपापेभ्यो एकबिल्वं शिवार्पणम् शालिग्रां शिलामेकां विप्राणां जातोर्पयेत् सोमयज्ञमहापुण्यम् एकबिल्वं शिवार्पणम् च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् महादेवच्च च प्रियम् बिल्ववृक्षं परच्यामि एकबिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय एकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमाप्नुत् सर्वपापविनिर्मुक्तः। शिवलोक